भविष्यपुराणम् उत्तरपर्व द्वादशाधिकशततमाऽध्यायः वृन्ताकव्रतविधिवर्णनम् श्रीकृष्णवाच अथतो वृन्ताकविधिं व्याख्यास्यामः संवत्सरं च षण्मासां स्त्रीन्मासान् वा न भक्षयेत् अथ भरण्यां मघायां वा एकरात्रोपवासं कृत्वा स्थण्डिले देवानहोयगन्धधूपपुष्पनैवेद्यदीपादिना पूजयेत् धर्मपाणिर्गन्धोदकेनावाहयेत् यमराजानं मावाहयामिं कालमावाहयामि नीलमावाहयामि चित्रगुप्तमावाहयामि वैवस्वतमावाहयामि मृत्युमावाहयामि परमिष्टिनमावाहयामि ते ततोग्नेमुपसमाधाय तिलाज्ये जुहुयात् यमराजाय स्वाहा कालाय स्वाहा नीलाय स्वाहा चित्रगुप्ताय स्वाहा वैवस्वताय स्वाहा मृत्यवे स्वाहा परमिष्टिने स्वाहेते अग्नेर्मोर्धेत्यहुतिस्त्वष्टशतं हुत्वा स्विष्टकृतिं कृत्वा प्रायश्चित्

पानः कृष्णयुगं कृष्णकम्बलं च दद्यात् ब्राह्मणान् भोजयित्वा आशिषो वाचयेत् पौण्डरिकाश्वमेधः सप्तकोटिसहस्राणि नाकपृष्ठे महीयते तजन्मान्तरं याव्यमलोकं न पश्यतीत्याह भगवान् बोधायनः वृन्ता कमप्रदिहतान्तर हेमसिद्धम् वृन्ता हेमसिद्धम् दद्यातक्र सन्वि यहा व्रत वत्सरमासमेकम्यं न पश्युष कदा चेम्य पश्युष कदा श्री भविष्य महापुराण उत्म उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे वृन्ताकव्रतविधिवर्णनं नाम द्वादशोत्तरशततमोऽध्यायः